शक्रेण संयति हतोऽपि बलिर्महात्मा शुक्रेण जीविततनुक्रतुवर्धितोष्मा विक्रान्तिमान् भयनिलीनसुरां त्रिलोकीं चक्रे वशे स तव चक्रमुखात् भीतः पुत्रार्तिदर्शनवशात् अदितिर्विषण्णा तं काश्यपं निजपतिं शरणं प्रपन्ना त्वत्पूजनं तदुदितं हि पयोव्रताख्यं सा द्वादशाहमचरत् त्वयि भक्तिपूर्णा तस्यावदौ त्वयि निलीनमतेरमुष्याः श्यामश्चतुर्भुज वपुः स्वयमाविरासीः नम्रां च तामिह भवत्तनयो भवेयं गोप्यम् अधीक्षणमिति प्रलपन्नयासीः त्वं काश्यपे तपसि सन्निददत्तदानीं प्राप्तोऽसि गर्भमदिते प्रणुतो विधात्रा प्रासूद च प्रकटवैष्णवदिव्यरूपं सा द्वादशी श्रवणपुण्यदिने भवन्तं नारायण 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 त्वं काश्यपे तपसि सन्निददत्तदानीं प्राप्तोऽसि गर्भमदिते प्रणुतो विधात्रा प्रासूद च प्रकटवैष्णवदिव्यरूपं सा द्वादशी श्रवणपुण्यदिने भवन्तं पुण्याश्रमं तमभिवर्षति पुष्पवर्षैः हर्षाकुले सुरकुले कृततूर्यघोषे बद्ध्वाञ्जलिं जय जयेति नुतः पितृभ्यां त्वं दक्षिणे पटुतमं वटुरूपमाधाः तावत् प्रजापतिमुखैरुपनीयमौञ्जी दण्डाजिनाक्षवलयादिविरर्च्यमानः ते दीप्यमानवपुरीशकृदाग्निकार्यः त्वं प्रास्थिता बलिगृहं प्रकृताश्वमेधं गात्रेण भावि महिमोचितगौरवं प्राक् व्यावृण्वतेव धरणीं चलयन्नयासीः छत्रं परोष्मदिरनार्तमिवाददानः दण्डं च दानवजनेष्विव सन्निधातुं तां नर्मदोत्तरतटे हयमेधशालाम् आसेदुषी त्वयि रुचा तव रुद्धनेत्रैः भास्वान् किमेष दगनोऽनुसनत्कुमारः योगीनुकोऽयमिति शुक्रमुखैः शशङ्के आनीतमाशु भृगुभिर्महसाभिभूतैः त्वां रम्यरूपमसुरपुलकावृदाङ्गः भक्त्या समेत्य सुकृती परिनिज्य पादौ तत्तोयमन्वधृतमूर्धनितीर्थतीर्थं प्रह्लादवंशजतया क्रतुभिर्द्विजेषु विश्वासतोऽनुददिदं दिदिचोऽभिलेवे यत्ते पदाम्बुगिरिशस्य शिरोबिलाल्यं सत्वं विभो गुरुपुरालय पालयेताः। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।